सर्वेभ्यो नमो नमः। देववाणी संस्कृतम् ई गुरुकुलम् यूट्यूब चलदृश्यं प्रति भवतां सर्वेषां हार्दिकं स्वागतम्। अद्य वयं गीतगायनश्रृङ्खलायाम् एकं लघुगीतं मिलित्वा गास्यामः। तस्य गीतस्य नाम वर्तते स्वागतगीतम्। कस्यचित् स्वागतार्थम् एतद् गीतं गीयते। अस्तु, आगच्छन्तु, मिलित्वा एतत् गीतं गास्यामः। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः। गुरो गीर्वाणभाषायाः त्वदीयं स्वागतं कुर्मः। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः। गुरो गीर्वाणभाषायाः त्वदीयं स्वागतं कुर्मः। दिनं नो धन्यतममेतत् इयं मङ्गलमयी वेला। वयं यद् बालकायेते त्वदीयं स्वागतं कुर्मः। दिनं नो धन्यतममेतत् इयं मङ्गलमयी वेला। वयं यद् बालकायेते त्वदीयं स्वागतं कुर्मः। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः। गुरो गीर्वाणभाषाया त्वदीयं स्वागतं कुर्मः। न काचिद् भावना भक्तिः, न काचित् साधना शक्तिः। परं श्रद्धा सुमाञ्जलिभिः त्वदीयं स्वागतं कुर्मः। न काचिद् भावना भक्तिः, न काचित् साधना शक्तिः। परं श्रद्धा सुमाञ्जलिभिः त्वदीयं स्वागतं कुर्मः। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः। गुरो गीर्वाणभाषायाः त्वदीयं स्वागतं कुर्मः। किमधिकं ब्रूमहे श्रीमन् निवेदनमेतदेवैकं। न बाला स्मृतिं नेयाः त्वदीयं स्वागतं कुर्मः। किमधिकं ब्रूमहे श्रीमन् निवेदनमेतदेवैकं। न बाला विस्मृतिं नेया
मदीयं स्वागतं कुर्मः महामहनीयमेधाविन् पदीयं स्वागतं कुर्मः गुरो गीर्वाणभाषायाः तदीयं स्वागतं कुर्मः महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः। एतत् स्वागतार्थं गीतं गीयते कुत्रचित् सम्मेलने सभायाम् आरम्भे। समीचीनम्, अस्तु अत्रैव विरमामः, पुनः शीघ्रं नूतनं गीतं स्वीकृत्य भवतां पुरस्तात् प्रस्तौमि। तावत् प्रतीक्षतां। सर्वेभ्यो नमो नमः।